श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहां तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषानहम् अश्वपूर्वं रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपाह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारमाब्दाज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तमिहोपह्वये श्रियं चन्द्रावां प्रभासां यशसां ज्वलन्तीं श्रियं लोकदेवजुष्टमुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्य बाह्या लक्ष्मी उपैतुमां देवसखः कीर्तिश्च मणिना सह प्रादुर्गतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासमलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीगं सर्वभूतानां तमिहोपह्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममकूतिं वाचः सत्यमसीमहि पशूनागं रूपमन्नस्य मयि श्रीश्रयतां कर्दमेव प्रजाभूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्ली तव च मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहाम् आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावहाम् ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यप्रभूतं गावदास्योऽस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्याधार्यमन्वहं श्रियः पञ्चदश्चरं च श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्रीरेव देवता पद्मासने पद्मऊरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षि येन सौख्यलभाम्यहम् अश्वदायि च गोधायि धनधायि महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तस्वाजाविगोरधां प्रजानां भवसि मातामायुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीसानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मी उपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनीं न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावर्दिवो अभ्यस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषोजहीं पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मतलायताक्षीं विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोर्यां लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणिखचितैः स्नापिता हेमकुम्भै नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दाशीभूतसमस्तदेववनितां लोकैकदीपां कुरुं श्रीमन्मन्दकटाक्षलब्धविभुद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी लक्ष्मी सरस्वतीं श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा परां कुशौ पाशमभीतिमुन्द्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते शक्तुमिव तौनापुनन्तो यत्र धीरा मनसा वाचमक्रत अत्र सखां यः सख्यानि जानते भद्रैषां लक्ष्मीर्निहितादिवाची प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु सलिलानि तक्ष्यत्येकपदी द्विपदी च चतुष्पदी अष्टापदी नवपदी बभूषि सहस्राक्षर परमे व्योमम् ॐ शान्तिः शान्तिः शान्तिः।